नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र रश्मि आदौ प्रमुखवार्ताः। ന്യൂസ് ഹെഡ്ലൈൻസ് brought to you by സാനിറ്ററി ആൻഡ് ബാത്റൂം ഫർണിച്ചറുകൾക്ക് കേരളം ഇന്ന് വരെ കണ്ടതിൽ വെച്ച് ഏറ്റവും കിടിലൻ ഓഫറുകൾ കിനോ ബസാർ. वन्दे मातरं निराकुर्वन् कांग्रेस् दलं रूक्ष विमर्शनम् अकरोत् केन्द्र गृहमन्त्री अमित शाह। कांग्रेस् नयं जननः भवति। राहुलस्य अनुचरणां लक्ष्यं न्यूनपक्ष प्रीणनं केवलं संसदि अङ्गीकृत नियमं कांग्रेस् अनुसरेत इति केन्द्र गृहमन्त्री। अफगानाय समाश्वासं प्रदीय भारतं काबुलस्य सर्वकारीय स्वास्थ्य केन्द्रेभ्यः अवश्य औषधानि वैद्यकीय वस्तूनि च वितरणम् अकरोत्। भारतं प्रशंसयति अन्ताराष्ट्र समाजम्। वीणा रियास् दम्पतिभ्यः हवाला व्यवहारं वर्तते वेति सन्देहः। रियासं विरुध्य प्रमाणानि प्राप्तानि। निर्वाचन प्रचारणाय हवालाधनं व्ययीकृतम्। 21-2000 वर्षे सोलस् नामक यन्त्रागारं प्रति च धननिक्षेपं प्रवृत्तं। वीणां प्रति फेमा अभियोगपञ्जीकरणाय निर्णयः। वार्ताः विस्तरेण। कश्मीर भारतस्य अविभाज्य घटकमिति भारतस्य अमेरिकीय राजदूतस्य ख्यापनाय विमुखो भूत्वा पाकिस्तान जम्मूकश्मीर सन्दर्शनवेलायाम् आसीत् यूएस् स्थानपति सर्जियो गोर् एवं परामर्शयत्। पश्चात् पाकिस्तानस्य यूएस् नयतन्त्रप्रतिनिधिम् आहूय प्रतिषेधं बोधयत् पाकिस्तान। कश्मीर भारतस्य घटकम् इति ह्यः एव यूएस् भारतीय स्थानपति सर्जियो गोर् उक्तवान् आसीत्। यूएस् स्थानपतिनः विशदीकरणम् इदं पाकिस्तानस्य अस्वस्थतां जनयति स्म। न केवलं काश्मीरं प्रति अमेरिकायाः पौराणां यात्राम् अपि तिरस्कृत्य विषयं परिशोधयिष्यति इत्यपि सर्जियो गोर् अवोचत्। Here knows I'm the U.S. ambassador to India, and this is an important part of India, and so I'm here visiting for the first time. It is an incredibly beautiful place, and so I'm thrilled to be here, thrilled to see this place. We just had a very good meeting, and we have some follow-ups that we hope to take back to Washington, back to Delhi. But a very warm, a very cordial, and we look forward to building this relationship forward. पाकिस्तानस्थ अमेरिकायाः स्थानपतिम् आह्वानं कृत्वा ह्यः एव स्वीय प्रतिषेधं ज्ञापयित्वा पाकिस्तान कश्मीर भारतस्य भागः नास्ति, केवलं तर्कप्रदेशः भवति इति दुर्व्याख्यानं कर्तुं परिश्रमं करोति पाकिस्तान। कश्मीर विषये अन्यस्य हस्ताक्षेपम् अङ्गीकर्तुं न शक्यते इति भारतस्य सुचिन्तितं निर्णयः लोकवेदिषु भारतेन व्यक्तं कृतम् अस्ति। वार्तादलं जनम्। भारतस्य देशीय गीतं वन्दे मातरं निराकुर्वन् कांग्रेस् दलं रूक्ष विमर्शनम् अकरोत् केन्द्र गृहमन्त्री अमित शाह। 37-90 शतके देशीयगीतस्य वन्दे मातरस्य विभजनं कृत्वा भारतविभजनाय प्रारम्भम् अकरोत् कांग्रेस् नयं जननः भवति। राहुलः तथा अनुचराः न्यूनपक्षप्रीणनम् अनुवर्तयति। भारतीयाः एकमनसा प्रीणननयं निराकुर्यादिति अमित शाह उन्नायत्। संसदि अङ्गीकृत नियमं कांग्रेस् अनुसरेत इति केन्द्र गृहमन्त्री प्रास्तौत। आविश्वस्तरे कारुण्य सन्देशं प्रसरति भारतं। समीपराष्ट्राणां दुरितबाधितेभ्यः साहाय्यहस्तं प्रदीयन् प्रधानमन्त्री नरेन्द्रमोदिनः नयतन्त्रनयानाम् अङ्गतया अफगानिस्तानस्य काबुले वर्तमानेभ्यः सर्वकारीय स्वास्थ्य केन्द्रेभ्यः जीवनरक्षा औषधानि तथा वैद्यकीय वस्तूनि च वितरणम् अकरोत् भारतम्। विदेशकार्यमन्त्रालयस्य औद्योगिक वक्ता साहाय्यप्रदानविषयं सामाजिकमाध्यमम् एक्स् द्वारा चित्राणि सहितं प्रकाशनमकरोत्। प्रतिसन्धिघट्टेषु समीपराष्ट्रस्य सामान्यजनेभ्यः साहाय्यं करोति इति भारतस्य कर्कशनयं काबुले प्रकटं जातम्। काबुलस्य सर्वकारीयस्वास्थ्यकेन्द्रेषु रुग्णेभ्यः वितरणाय जीवनरक्षा औषधानि आरोग्यसामग्रिणः च अदात् भारतम्। विदेशकार्यमन्त्रालयस्य वक्ता औपचारिकविज्ञापनं कृतं विषयोऽयं मेखलायां भारतं पालयन् मानुषिकमूल्यानां प्रमाणानि सन्ति। विदेशकार्यमन्त्रालयस्य एक्स्पोर्ट्द्वारा सहायसामग्रिणः प्रदीयन् चित्राणि उपारोपणं कृतानि सन्ति। राजनैतिकभेदानां मध्ये अफगान जनतायाः आरोग्यसंरक्षणाय निरन्तरं सहायप्रदाने भारतं सर्वदा
अग्रगण्यं भवति। कालेभ्यः भोज्यधान्य औषधानि च प्रदीयन् अफ्गानिस्तानाय सहायं प्रदीयन् मोदीसर्वकारस्य विदेशनयम् अन्ताराष्ट्रतले प्रशंसाम् आर्जयति। दुरन्तप्रतिसन्धिषु निबद्धितेभ्यः सहायप्रदानं भारतस्य परम्परागतकारुण्यप्रवृत्तयः आगोलतले गम्भीरतां वर्धयति। वार्तादलं जनम्। वन्दे मातरस्य प्रथमचरणद्वयमेव आलपति इति कांग्रेस् दलस्य निर्णयः अपलपनीयमिति भारतीयजनतादलम्। राष्ट्राय प्राणाहुतिं कृतानां भारतीयानाम् अवमाननं करोति कांग्रेस्। भारतीयजनतादलाध्यक्षः नितिन् नबीन् एवं विमर्शयत्। वन्देमातरम् आलापने 37-90 वर्षे स्वीकृत निर्णयात् परिवर्तनं नास्ति इति दृढीकृत्य कांग्रेस् प्रवर्तकसमिति प्रमेयम्। एतस्मात् देशीयगीतं वन्देमातरं पूर्णतया आलापनं कर्तुं सिद्धाः न इति कांग्रेस् दलं व्यक्तं करोति। इदं कांग्रेस् निर्णयं रूक्षतया विमर्शनं कृत्वा बीजेपी अध्यक्षः नितिन् नबीन् राष्ट्रस्य स्वातन्त्र्यतया प्रयत्नं कृतवतां जीवत्यागं कृतवताम् अपमाननं कृतवतां कांग्रेस् दलेन अपमाननं क्रियते इति एक्स माध्यमे सः अवोचत्। से बड़ा है उनका कार्य समिति का प्रस्ताव, और वो भी कब? गुलामी के कालखंड की कार्य समिति 1937 का प्रस्ताव, और वो भी कौन सा प्रस्ताव जो जिन्ना की मुस्लिम लीग के आगे पूरी तरीके से आत्मसमर्पण करके कांग्रेस ने किया था। कांग्रेस् दलस्य अयं निर्णयः ते नूतन मुस्लिं लीग् भवितुम् इति अभ्यूहं समाप्तमस्ति। ते स्वयं मुस्लिं लीग् दलम् एव इति स्पष्टमिति सः अवोचत्। कांग्रेस् दलं विरुद्ध्य रूक्षविमर्शनं वर्तते अधुना। वार्तादलं जनम्। देहल्याः पाकिस्तानीयदूतावासस्य परितः वर्तमानसुरक्षाभित्त्यः निवारिताः सन्ति। भारोद्वहनयन्त्राणि उपयुज्य आसीत् दूतावासपरिसरे संस्थापिताः तत्कालीनभित्त्यः निवारिताः अभवन्। पूर्वम् इस्लामाबादस्थ भारतीयदूतावासस्य सुरक्षाभित्त्यः निवारिताः पाकिस्तान् याननिस्थानकाय अनुमितस्थलं च प्रत्याहरणम् अकरोत्। पश्चादस्ति समानशैल्या भारतं प्रतिकरोत्। वार्ता संस्कृतमत्र सम्बद्धिते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।